श्रीलक्ष्मीनृसिंहदर्शनस्तोत्रम् रुद्र उवाच अथ देवगणाः सर्वे ऋषयश्च तपोदना ब्रह्मरुद्रौ पुरस्कृत्य शनैः समाययुः ते प्रसादयितुं भीता ज्वलन्तम् सर्वतोमुखम् मातरं जगतां धात्रीम् चिन्तयामासुरीश्वरीं हिरण्यवर्णां हरिणीं सर्वोपद्रवनाशिनीं विष्णोर्नित्यानवन्द्याङ्गीं ध्यात्वा नारायणप्रियां देवी सूक्तं जपैर्भक्त्या नमश्चक्रुः सनातनीं तैश्चिन्त्यमाना सा देवी तत्रैवाविरभूत्तदा चतुर्भुजा विशालाक्षी सर्वाभरणभूषिता दुकूलवस्त्रसंवीता दिव्यमाल्यानुलेपना ताम् दृष्ट्वा देवदेवस्य प्रियाम् सर्वे दिवौकसः ऊचूः प्राञ्जलयो देवी प्रसन्नं कुरु प्रियम् त्रैलोक्यस्याभयं स्वामी यथा तथा कुरु इत्युक्ता सहसा देवी तम् प्रपद्यजनार्दनम् प्रणिपत्य नमस्कृत्य सा प्रसीदेत्युवाच तम् तां दृष्ट्वा महिषीं स्वस्य प्रियां सर्वेश्वरो हरिः रक्षः शरीरजं क्रोधम् सर्वं तत्याजवत्सलः अङ्केनादायतां देवीं समाश्लिष्य दयानिधिः कृपासुधाद्रशदृष्ट्या वै ततो जय जयेत्युच्चै स्तुवतां नमतां तथा तद्दयादृष्टिदृष्टानाम् सानन्दः सम्भ्रमोऽभवत् ततो देवगणा सर्वे हर्षनिर्भरमानसा ऊचुः प्राञ्जलयो देवं नमस्कृत्वा नृकेसरीं द्रष्टुमत्यद्भुतं तेजो न शक्तास्म जगत्पते अत्यद्भुतमिदं रूपं बहुबाहुपदान्वितं त्रयसमाक्रान्तं तेजस्तीक्ष्णतरं तव द्रष्टुं स्थातुं न शक्तास्म सर्व एव दिवौकसा इत्यर्तितस्तैर्विभुधैस्तेजस्तदतिभीषणम् उपसंहृत्यदेवेशो बभूवा सुखदर्शनः कालेन्दुसङ्काशः पुण्डरीकनिभेक्षणा का सुधामयसटापुञ्जा विद्युत्कोटिनिभः शुभः नानारत्नमयैर्दिव्यै केयूरैकटकान्वितै बाहुभिः कल्पवृक्षस्य फलयुग्विटपैरिव चतुर्भिः कोमलैर्दिव्यैरन्वितः परमेश्वरः जपा शोभितः करपल्लवै गृहीतशङ्खचक्राभ्याम् उद्बाहुभ्यां विराजितः वरदाभयहस्ताभ्याम् इतराभ्यां नृकेसरी इतरा श्रीवत्सकौ भोरस्को वनमाला विभूषितः उद्यद्धिनकराभाभ्याम् कुण्डलाभ्यां विराजितः हारनूपूरकेयूरभूषणाद्यैरलङ्कृतः भूषणाद्यैरलङ्कृतः युक्तो राजते नरकेसरी लक्ष्मीनृसिंहं तं दृष्ट्वा देवताश्च चमहर्षयः आनन्दाश्रुजलैः सिक्तः हर्षनिर्भरचेतसा आनन्दसिन्धुमग्नास्ते नमश्चक्रुर्निरन्तरम् अर्चयामासुरात्मेशम् दिव्यपुष्पानुलेपनै रत्नकुम्भैसुधापूर्णैरविशिश्च सनातनम् वस्त्रैराभरणैर्घञ्जैः पुष्पैधूपैर्मनोरमैर्दीपैर्निवेदनैर्दिव्यैरर्चयित्वा नृकेसरिम् तुष्टुभुः स्तुतिभिर्धिर्व्यैर्नर्मश्चक्रुर्मुहुर्मः ततः प्रसन्नो लक्ष्मीशास्तेषामिष्ठान्वरान् ददौ इति श्रीपद्मपुराणे उत्तरखण्डे अष्टत्रिंशदधिकशततमोऽध्याये श्रीलक्ष्मीनृसिंहदर्शनस्तोत्रम्